ॐ श्री सांब सदाशिवाय नमः। प्रिय भक्तों, आज हम आपके लिए देवादिदेव महादेव की विशेष कृपा प्राप्त कराने वाला, भाग्य को प्रबल बनाने वाला अत्यंत ही शक्तिशाली स्तोत्र लेकर आए हैं। यह स्तोत्र महादेव स्तोत्र के नाम से जाना जाता है। जो भी भक्त इसे नित्य श्रवण करता है वह महादेव की कृपा का पात्र हो जाता है। उसे जीवन के हर क्षेत्र में सफलता प्राप्त होती है, वह भय मुक्त हो जाता है, अकाल मृत्यु का भय भी समाप्त हो जाता है और सभी प्रकार के रोगों से मुक्ति भी उसे प्राप्त होती है। देवों के देव महादेव आशुतोष हैं, जो अपने भक्तों की पुकार को शीघ्र ही श्रवण कर लेते हैं। तो आइए भगवान श्री भोलेनाथ की कृपा प्राप्त करने के लिए इस पावन स्तोत्र को श्रवण करते हैं। श्री महादेव स्तोत्रम्। बृहस्पतिर्वाच। जय देव परानंद, जय चित सत्य विग्रहा, जय संसार लोकघ्न, जय पाप हर प्रभु, जय पूर्ण महादेव, जय देवारि मर्दना, जय कल्याण देवेश, जय त्रिपुर मर्दना, जय अहंकार शत्रुघ्न, जय माया विषापहा, जय वेदांत संवेद्य, जय वाचाम गोचरा, जय रागहर श्रेष्ठ, जय विद्वेषहराग्रज, जय सांब सदाचार, जय देव समाहिता, जय ब्रह्मादिभिः पूज्य, जय विष्णोः परामृता, जय विद्या महेशाना, जय विद्या प्रदानिसं, जय सर्वांग संपूर्ण नागाभरण भूषणा, जय ब्रह्म विदां प्राप्य, जय भोगापवर्गदा, जय कामहर प्राज्ञ, जय कारुण्य विग्रहा, जय भस्म महादेव, जय भस्माव गुंठितः, जय भस्मरतानां तु पाशभंग परायणा, जय हृत पंकजे नित्यं यतिभिः पूज्य विग्रहा। श्रीसूत उवाच। इति स्तुत्वा महादेवं प्रणिपत्य बृहस्पतिः कृतार्थ क्लेश निर्मुक्तो भक्त्या परवशो भवेत्। यैदं पठते नित्यं सन्ध्ययोरुभयोरपि भक्तिपारं गतो भूत्वा परं ब्रह्माधिगच्छति। गङ्गाप्रवाहवत्तस्य वाग्विभूतिर्विजृम्भते बृहस्पति समो बुद्ध्या गुरुभक्त्या मया समः। पुत्रार्थी लभते पुत्रान्, कन्यार्थी कन्यकामिमात्, ब्रह्मवर्चसकामस्तु तदाप्नोति न संशयः। तस्माद्भवद्भिर्मुनयः सन्ध्ययोरुभयोरपि जप्यं स्तोत्रमिदं पुण्यं देवदेवस्य भक्तितः। बृहस्पतिर्वाच। जय देव परानंद, जय चित सत्य विग्रहा, जय संसार लोकघ्न, जय पाप हर प्रभु, जय पूर्ण महादेव, जय देवारि मर्दना, जय कल्याण देवेश, जय त्रिपुर मर्दना, जय अहंकार शत्रुघ्न, जय माया विषापहा, जय वेदांत संवेद्य, जय वाचाम गोचरा, जय रागहर श्रेष्ठ, जय विद्वेषहराग्रज, जय सांब सदाचार, जय देव समाहिता, जय ब्रह्मादिभिः पूज्य, जय विष्णोः परामृता। जय विद्या महेशाना जय विद्या प्रदानिसम जय सर्वांग संपूर्ण नागाभरण भूषणा जय ब्रह्म विदाम प्राप्य जय भोगापवर्गदा जय कामहर प्राज्ञ जय कारुण्य विग्रहा जय भस्म महादेव जय भस्माव गुंठितः जय भस्मरतानां तु पाशभंग परायणा जय हृत्पंकजे नित्यं यतिभिः पूज्य विग्रहा। श्रीसूत उवाच इति स्तुत्वा महादेवं प्रणिपत्य बृहस्पतिः कृतार्थ क्लेश निर्मुक्तो भक्त्या परवशो भवेत्। यैदं पठते नित्यं सन्ध्ययोरुभयोरपि भक्तिपारं गतो भूत्वा परं ब्रह्माधिगच्छति। गङ्गाप्रवाहवत्तस्य वाग्विभूतिर्विजृम्भते बृहस्पति समो बुद्ध्या गुरुभक्त्या मया समः। पुत्रार्थी लभते पुत्रान् कन्यार्थी कन्यकामिमात् ब्रह्मवर्चसकामस्तु तदाप्नोति न संशयः। तस्माद्भवद्भिर्मुनयः सन्ध्ययोरुभयोरपि जप्यं स्तोत्रमिदं पुण्यं देवदेवस्य भक्तितः। बृहस्पतिर्वाच जय देव परानंद जय चित्सत्य विग्रहा जय संसार लोकघ्न जय पापहर प्रभु जय पूर्ण महादेव जय देवारि मर्दना जय कल्याण देवेश जय त्रिपुर मर्दना जयाहंकार शत्रुघ्न जय माया विशापः जय वेदांत संवेद्य जय वाचामि गोचरा जय रागहर श्रेष्ठ जय विद्वेषहराग्रज जय साम्ब सदाचार जय देव समाहिता जय ब्रह्मादिभिः पूज्य जय विष्णोः परामृता जय विद्या महेशाना जय विद्या प्रदानिसम जय सर्वांग संपूर्ण नागाभरण भूषणा जय ब्रह्म विदाम प्राप्य जय भोगापवर्गदा जय कामहर प्राज्ञ जय कारुण्य विग्रहा जय भस्म महादेव जय भस्माव गुंठितः जय भस्मरतानां तु पाशभंग परायणा जय हृत्पंकजे नित्यं यतिभिः पूज्य विग्रहा। श्रीसूत उवाच इति स्तुत्वा महादेवं प्रणिपत्य बृहस्पतिः कृतार्थ क्लेश निर्मुक्तो भक्त्या परवशो भवेत्। यैदं पठते नित्यं सन्ध्ययोरुभयोरपि भक्तिपारं गतो भूत्वा परं ब्रह्माधिगच्छति। गङ्गाप्रवाहवत्तस्य वाग्विभूतिर्विजृम्भते बृहस्पति समो बुद्ध्या गुरुभक्त्या मया समः। पुत्रार्थी लभते पुत्रान् कन्यार्थी कन्यकामिमात् ब्रह्मवर्चसकामस्तु तदाप्नोति न संशयः। तस्माद्भवद्भिर्मुनयः सन्ध्ययोरुभयोरपि जप्यं स्तोत्रमिदं पुण्यं देवदेवस्य भक्तितः। बृहस्पतिर्वाच जय देव परानंद जय चित्सत्य विग्रहा जय संसार लोकघ्न जय पापहर प्रभु जय पूर्ण महादेव जय देवारि मर्दना जय कल्याण देवेश जय त्रिपुरमर्दना। जयाहंकार शत्रुघ्न जय माया विशापहा। जय वेदांत संवेद्य जय वाचामि गोचरा। जय रागहर श्रेष्ठ जय विद्वेषहराग्रज। जय साम्ब सदाचार जय देव समाहिता। जय ब्रह्मादिभिः पूज्य जय विष्णोः परामृता। जय विद्या महेशाना जय विद्या प्रदानिसम्। जय सर्वांग संपूर्ण नागाभरण भूषणा। जय ब्रह्मविदां प्राप्य जय भोगापवर्गदा। जय कामहर प्राज्ञ जय कारुण्य विग्रहा। जय भस्म महादेव जय भस्माव गुंठितः। जय भस्मरतानां तु पाशभंग परायणा। जय हृत्पंकजे नित्यं यतिभिः पूज्य विग्रहा। श्रीसूत उवाच इति स्तुत्वा महादेवं प्रणिपत्य बृहस्पतिः। कृतार्थः क्लेश निर्मुक्तो भक्त्या परवशो भवेत्। य इदं पठते नित्यं सन्ध्ययोरुभयोरपि भक्तिपारं गतो भूत्वा परं ब्रह्माधिगच्छति। गङ्गाप्रवाहवत्तस्य वाग्विभूतिर्विजृम्भते। बृहस्पति समो बुद्ध्या गुरुभक्त्या मया समः। पुत्रार्थी लभते पुत्रान् कन्यार्थी कन्यकामिमात्। ब्रह्मवर्चसकामस्तु तदाप्नोति न संशयः। तस्माद्भवद्भिर्मुनयः सन्ध्ययोरुभयोरपि जप्यं स्तोत्रमिदं पुण्यं देवदेवस्य भक्तितः। बृहस्पतिर्उवाच जय देव परानन्द जय चित्सत्यविग्रहा। जय संसारलोकघ्न जय पापहर प्रभो। जय पूर्ण महादेव जय देवारिमर्दना। जय कल्याण देवेश जय त्रिपुरमर्दना। जयाहंकार शत्रुघ्न जय माया विशापहा। जय वेदांत संवेद्य जय वाचामि गोचरा। जय रागहर श्रेष्ठ जय विद्वेषहराग्रज। जय साम्ब सदाचार जय देव समाहिता। जय ब्रह्मादिभिः पूज्य जय विष्णोः परामृता। जय विद्या महेशाना जय विद्या प्रदानिसम्। जय सर्वांग संपूर्ण नागाभरण भूषणा। जय ब्रह्मविदां प्राप्य जय भोगापवर्गदा। जय कामहर प्राज्ञ जय कारुण्य विग्रहा। जय भस्म महादेव जय भस्माव गुंठितः। जय भस्मरतानां तु पाशभंग परायणा। जय हृत्पंकजे नित्यं यतिभिः पूज्य विग्रहा। श्रीसूत उवाच इति स्तुत्वा महादेवं प्रणिपत्य बृहस्पतिः। कृतार्थः क्लेश निर्मुक्तो भक्त्या परवशो भवेत्। य इदं पठते नित्यं सन्ध्ययोरुभयोरपि भक्तिपारं गतो भूत्वा परं ब्रह्माधिगच्छति। गङ्गाप्रवाहवत्तस्य वाग्विभूतिर्विजृम्भते। बृहस्पति समो बुद्ध्या गुरुभक्त्या मया समः। पुत्रार्थी लभते पुत्रान् कन्यार्थी कन्यकामिमात्। ब्रह्मवर्चसकामस्तु तदाप्नोति न संशयः। तस्माद्भवद्भिर्मुनयः सन्ध्ययोरुभयोरपि जप्यं स्तोत्रमिदं पुण्यं देवदेवस्य भक्तितः। बृहस्पतिर्वाच जय देव परानन्द जय चित्सत्यविग्रहा जय संसारलोकघ्न जय पापहर प्रभु जय पूर्ण महादेव जय देवारिमर्दन जय कल्याण देवेश जय त्रिपुरमर्दन जयाहंकार शत्रुघ्न जय माया विशापः जय वेदांत संवेद्य जय वाचामि गोचरा जय रागहर श्रेष्ठ जय विद्वेषहराग्रज जय साम्ब सदाचार जय देव समाहिता जय ब्रह्मादिभिः पूज्य जय विष्णोः परामृता जय विद्या महेशाना जय विद्या प्रदानिसं जय सर्वांग संपूर्ण नागाभरणभूषणा जय ब्रह्मविदां प्राप्य जय भोगापवर्गदा जय कामहर प्राज्ञ जय कारुण्य विग्रहा जय भस्म महादेव जय भस्माव गुंठितः जय भस्मरतानां तु पाशभंग परायणा जय हृत्पंकजे नित्यं यतिभिः पूज्य विग्रहा। श्रीसूत उवाच इति स्तुत्वा महादेवं प्रणिपत्य बृहस्पतिः कृतार्थः क्लेश निर्मुक्तो भक्त्या परवशो भवेत्। यैदं पठते नित्यं सन्ध्ययोरुभयोरपि भक्तिपारं गतो भूत्वा परं ब्रह्माधिगच्छति। गङ्गाप्रवाहवत्तस्य वाग्विभूतिर्विजृम्भते बृहस्पति समो बुद्ध्या गुरुभक्त्या मया समः। पुत्रार्थी लभते पुत्रान् कन्यार्थी कन्यकामिमात् ब्रह्मवर्चसकामस्तु तदाप्नोति न संशयः। तस्माद्भवद्भिर्मुनयः सन्ध्ययोरुभयोरपि जप्यं स्तोत्रमिदं पुण्यं देवदेवस्य भक्तितः। बृहस्पतिर्वाच जय देव परानन्द जय चित्सत्यविग्रहा जय संसारलोकघ्न जय पापहर प्रभु जय पूर्ण महादेव जय देवारिमर्दन जय कल्याण देवेश जय त्रिपुरमर्दन जयाहंकार शत्रुघ्न जय माया विशापः जय वेदांत संवेद्य जय वाचामि गोचरा जय रागहर श्रेष्ठ जय विद्वेषहराग्रज जय साम्ब सदाचार जय देव समाहिता जय ब्रह्मादिभिः पूज्य जय विष्णोः परामृता जय विद्या महेशाना जय विद्या प्रदानिसं जय सर्वांग संपूर्ण नागाभरणभूषणा जय ब्रह्मविदां प्राप्य जय भोगापवर्गदा जय कामहर प्राज्ञ जय कारुण्य विग्रहा जय भस्म महादेव जय भस्माव गुंठितः जय भस्मरतानां तु पाशभंग परायणा जय हृत्पंकजे नित्यं यतिभिः पूज्य विग्रहा। श्रीसूत उवाच इति स्तुत्वा महादेवं प्रणिपत्य बृहस्पतिः कृतार्थः क्लेश निर्मुक्तो भक्त्या परवशो भवेत्। यैदं पठते नित्यं सन्ध्ययोरुभयोरपि भक्तिपारं गतो भूत्वा परं ब्रह्माधिगच्छति। गङ्गाप्रवाहवत्तस्य वाग्विभूतिर्विजृम्भते बृहस्पति समो बुद्ध्या गुरुभक्त्या मया समः। पुत्रार्थी लभते पुत्रान् कन्यार्थी कन्यकामिमात् ब्रह्मवर्चसकामस्तु तदाप्नोति न संशयः। तस्माद्भवद्भिर्मुनयः सन्ध्ययोरुभयोरपि जप्यं स्तोत्रमिदं पुण्यं देवदेवस्य भक्तितः। बृहस्पतिर्वाच जय देव परानन्द जय चित्सत्यविग्रहा जय संसारलोकघ्न जय पापहर प्रभो जय पूर्ण महादेव जय देवारिमर्दन जय कल्याण देवेश जय त्रिपुरमर्दन जयाहंकार शत्रुघ्न जय माया विशापः जय वेदांत संवेद्य जय वाचाम गोचरा जय रागहर श्रेष्ठ जय विद्वेषहराग्रज जय साम्ब सदाचार जय देव समाहिता जय ब्रह्मादिभिः पूज्य जय विष्णोः परामृता जय विद्या महेशाना जय विद्या प्रदानिसम् जय सर्वांग संपूर्ण नागाभरणभूषणा जय ब्रह्मविदां प्राप्य जय भोगापवर्गदा जय कामहर प्राज्ञ जय कारुण्य विग्रहा जय भस्म महादेव जय भस्माव गुण्ठितः जय भस्मरतानां तु पाशभङ्गपरायणा जय हृत्पङ्कजे नित्यं यतिभिः पूज्य विग्रहा। श्रीसूत उवाच इति स्तुत्वा महादेवं प्रणिपत्य बृहस्पतिः कृतार्थः क्लेश निर्मुक्तो भक्त्या परवशो भवेत्। यैदं पठते नित्यं सन्ध्ययोरुभयोरपि भक्तिपारं गतो भूत्वा परं ब्रह्माधिगच्छति। गङ्गाप्रवाहवत्तस्य वाग्विभूतिर्विजृम्भते बृहस्पति समो बुद्ध्या गुरुभक्त्या मया समः। पुत्रार्थी लभते पुत्रान् कन्यार्थी कन्यकामिमात् ब्रह्मवर्चसकामस्तु तदाप्नोति न संशयः। तस्माद्भवद्भिर्मुनयः सन्ध्ययोरुभयोरपि जप्यं स्तोत्रमिदं पुण्यं देवदेवस्य भक्तितः। बृहस्पतिर्वाच जय देव परानन्द जय चित्सत्यविग्रहा जय संसारलोकघ्न जय पापहर प्रभो जय पूर्ण महादेव जय देवारिमर्दन जय कल्याण देवेश जय त्रिपुरमर्दन जयाहंकार शत्रुघ्न जय माया विशापः जय वेदांत संवेद्य जय वाचाम गोचरा जय रागहर श्रेष्ठ जय विद्वेषहराग्रज जय साम्ब सदाचार जय देव समाहिता जय ब्रह्मादिभिः पूज्य जय विष्णोः परामृता जय विद्या महेशाना जय विद्या प्रदानिसम् जय सर्वांग संपूर्ण नागाभरणभूषणा जय ब्रह्मविदां प्राप्य जय भोगापवर्गदा। जय कामहर प्राज्ञ जय कारुण्य विग्रह जय भस्म महादेव जय भस्माव गुंठितः जय भस्मरतानां तु पाशभंगपरायण जय हृत्पङ्कजे नित्यं यतिभिः पूज्य विग्रह। श्रीसूत उवाच इति स्तुत्वा महादेवं प्रणिपत्य बृहस्पतिः कृतार्थः क्लेश निर्मुक्तो भक्त्या परवशो भवेत्। यैदं पठते नित्यं सन्ध्ययोरुभयोरपि भक्तिपारं गतो भूत्वा परं ब्रह्माधिगच्छति। गङ्गाप्रवाहवत्तस्य वाग्विभूतिर्विजृम्भते बृहस्पति समो बुद्ध्या गुरुभक्त्या मया समः। पुत्रार्थी लभते पुत्रान् कन्यार्थी कन्यकामिमात् ब्रह्मवर्चसकामस्तु तदाप्नोति न संशयः। तस्माद्भवद्भिर्मुनयः सन्ध्ययोरुभयोरपि जप्यं स्तोत्रमिदं पुण्यं देवदेवस्य भक्तितः। बृहस्पतिर्उवाच जय देव परानन्द जय चित्सत्यविग्रहा जय संसारलोकघ्न जय पापहर प्रभो जय पूर्ण महादेव जय देवारिमर्दन जय कल्याण देवेश जय त्रिपुरमर्दन जयाहंकार शत्रुघ्न जय माया विशापः जय वेदांत संवेद्य जय वाचामि गोचरा जय रागहर श्रेष्ठ जय विद्वेषहराग्रज जय साम्ब सदाचार जय देव समाहिता जय ब्रह्मादिभिः पूज्य जय विष्णोः परामृता जय विद्या महेशाना जय विद्या प्रदानिसम् जय सर्वांग संपूर्ण नागाभरणभूषण जय ब्रह्मविदां प्राप्य जय भोगापवर्गदा जय कामहर प्राज्ञ जय कारुण्य विग्रह जय भस्म महादेव जय भस्माव गुंठितः जय भस्मरतानां तु पाशभंगपरायण जय हृत्पङ्कजे नित्यं यतिभिः पूज्य विग्रह। श्रीसूत उवाच इति स्तुत्वा महादेवं प्रणिपत्य बृहस्पतिः कृतार्थः क्लेश निर्मुक्तो भक्त्या परवशो भवेत्। यैदं पठते नित्यं सन्ध्ययोरुभयोरपि भक्तिपारं गतो भूत्वा परं ब्रह्माधिगच्छति। गङ्गाप्रवाहवत्तस्य वाग्विभूतिर्विजृम्भते बृहस्पति समो बुद्ध्या गुरुभक्त्या मया समः। पुत्रार्थी लभते पुत्रान् कन्यार्थी कन्यकामिमात् ब्रह्मवर्चसकामस्तु तदाप्नोति न संशयः। तस्माद्भवद्भिर्मुनयः सन्ध्ययोरुभयोरपि जप्यं स्तोत्रमिदं पुण्यं देवदेवस्य भक्तितः। बृहस्पतिर्उवाच जय देव परानन्द जय चित्सत्यविग्रह जय संसारलोकघ्न जय पापहर प्रभो जय पूर्ण महादेव जय देवारिमर्दन जय कल्याण देवेश जय त्रिपुरमर्दन जयाहंकार शत्रुघ्न जय माया विशापः जय वेदांत संवेद्य जय वाचामि गोचरा। जय रागहर श्रेष्ठ जय विद्वेषहराग्रज जय साम्ब सदाचार जय देव समाहिता जय ब्रह्मादिभिः पूज्य जय विष्णोः परामृता जय विद्या महेशाना जय विद्या प्रदानिसम् जय सर्वांग संपूर्ण नागाभरण भूषणा जय ब्रह्मविदां प्राप्य जय भोगापवर्गदा जय कामहर प्राज्ञ जय कारुण्य विग्रहा जय भस्म महादेव जय भस्माव गुंठितः जय भस्मरतानां तु पाशभंग परायणा जय हृत्पंकजे नित्यं यतिभिः पूज्य विग्रहा। श्रीसूत उवाच इति स्तुत्वा महादेवं प्रणिपत्य बृहस्पतिः कृतार्थः क्लेश निर्मुक्तो भक्त्या परवशो भवेत्। यैदं पठते नित्यं सन्ध्ययोरुभयोरपि भक्तिपारं गतो भूत्वा परं ब्रह्माधिगच्छति। गङ्गाप्रवाहवत्तस्य वाग्विभूतिर्विजृम्भते बृहस्पति समो बुद्ध्या गुरुभक्त्या मया समः। पुत्रार्थी लभते पुत्रान् कन्यार्थी कन्यकामिमात् ब्रह्मवर्चसकामस्तु तदाप्नोति न संशयः। तस्माद्भवद्भिर्मुनयः सन्ध्ययोरुभयोरपि जप्यं स्तोत्रमिदं पुण्यं देवदेवस्य भक्तितः।